श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अथ एकोनविंशोऽध्यायः 21வது அத்தியாயம் கர்தமரது தவமும் பகவானது அருளும். இந்த அத்தியாயத்தில் 13லேருந்து 21வது ஸ்லோகா வரைக்கும் கர்தம கிருத்த ஸ்துதியும் இருக்கிறது. விதுர உவாச்ச स्वायम्भुवस्य च मनोर्वंशः परमसम्मतः कथ्यतां भगवन् यत्र मैथुनेनैधिरे प्रजाः प्रियव्रतः उत्तानपादौ सुतौ स्वायम्भुवस्य वै यथा धर्मं जुगुपतुः सप्तद्वीपवतीं महीम् तस्य वै दुहिता ब्रह्मन् देवहूतीति विश्रुता पत्नी प्रजापतेरुक्ता कर्दमस्य त्वया नग तस्यां स वै महायोगी युक्तायां योगलक्षणैः ससर्जगतिधा वीर्यं तन्मे शुश्रूषवे वध. रुचिर्यो भगवान् ब्रह्मन् दक्षो वा ब्रह्मणसुतः यथा ससर्ज भूतानि लब्ध्वा भार्यां च मानवीं. मैत्रेय उवाच प्रजासृजेति भगवान् कर्दमो ब्रह्मणोदितः सरस्वत्यां तपस्तेपे सहस्राणां समादश ततः समाधियुक्तेन क्रियायोगेन कर्दमः सम्प्रपेदे हरिं भक्त्या प्रपन्नवरदाशुषं तावत् प्रसन्नो भगवान् पुष्कराक्षकृते युगे दर्शयामास तं शक्तः शाब्दं ब्रह्म ददद्वपुः सतं विरजमर्काभं सितपद्मोत्पलस्रजं स्निग्धनीलालकव्रात वक्त्राब्जं विरजोम्भरं किरीटिनं कुण्डलिनं शङ्खचक्रगदाधरं श्वेतोत्पलक्रीडनकं मनस्पर्शस्मितेक्षणं विन्यस्तचरणाम्भोजं हंसदेशे गरुत्मतः दृष्ट्वा खेवस्थितं वक्षः श्रियं कौस्तुभगन्धरं जातहर्षो अपतन्मूर्ध्ना क्षितौ लब्धमनोरथः दीर्भिस्त्वभ्यगृणात् प्रीते स्वभावात्मा कृताञ्जलिः. ऋषिरुवाच கர்தமகிருதஸ்துதி ஆரம்பிக்கிறது. ऋषिरुवाच जुष्टं पदात्याखिल सत्वराशेः सांसिध्यमक्ष्णोस्तव दर्शनान्नः यद्दर्शनं जन्मभिरीट्य सद्भिः आशासते योगिनो रूढयोगाः ये मायया ते हदमेदशस्त्वत् पादारविन्दं भवसिन्धुभूतम् उपासते कामलवाय तेषां राशीषकामानिरयेऽपि ये स्युः तथा स चाहं परिवोढुकामः समानशीलां गृहमेदधेनुम् उपेयिवान्मूलमशेषमूलं दुराशयः कामदुःखाङ्घ्रिभस्य प्रजापतेस्तेव च साधीशतन्त्या लोकः किलायं कामहतोऽनुबद्धः अहं च लोकानुगतो वहामि बलिं च शुक्लानिमिषाय तुभ्यं लोकांश्च लोकानुगतान् पशूंश्च हित्वा श्रितास्ते चरणातपत्रं परस्परं त्वद्गुणवादसीधो पीयूषनिर्यापितदेहधर्माः ते जराक्षभ्रमिरायुरेषां त्रयोदशारं त्रिशतं षष्टिपर्व
षण्णेम्यनन्दच्छति यत्तृणाभिः करालस्रोतो जगताच्छिद्यद्धावत् एकस्वयं सञ्जगदस्य सृक्षया द्वितीययात्मन् अधियोगमायया सृजत्यदः पासि पुनर्ग्रसिष्यसे यतोर्ननाभिर्भगवन् स्वशक्तिभिः नैतद्भदादीशपदं तवेप्सितं यन्मायया नस्तनुषे भूतसूक्ष्मम् अनुग्रहायास्त्वपि अर्हि मायया लसत्तुलस्या तनुवा विलक्षितः तं त्वानुभूत्योपरतः क्रियार्थं स्वमायया वर्तितलोकतन्त्रं नमाम्यभीक्ष्णं नमनीयपाद सरोजमल्पीयसि कामवर्षम् कर्दमस्तुति நிறைவடைகிறது ऋषिरुवाच इत्यव्यलीकं प्रणुतोऽब्जनाभस्तमाभभाषे वचसामृतेन सुपर्णपक्षोपरिरोचमानः प्रेमस्मितोद्वीक्षणविभ्रमद्भ्रूः श्रीभगवानुवाच विदित्वा तव चैत्यं मे पुरैव समयोजितत् यदर्थम् आत्मनियमैस्त्वयैवाहं समर्चितः न वै जातुमृषैव स्यात् प्रजाध्यक्षमदर्हणं भवेद्विदेष्वतितरां मयि सङ्गृभिदात्मनां प्रजापतिः सुतः सम्राट् मनुर्विख्यातमङ्गलः ब्रह्मावर्तं योधिवसन् शास्ति सप्तार्णवां महीं सचेह विप्रराजर्षिर्महिष्या शतरूपया आयास्यति दिदृक्षुस्त्वां परश्वो धर्मकोविदः आत्मजामसिताबाङ्गीं वयशीलगुणान्वितां मृगयन्तीं पतिं दास्यत्यनुरूपायते प्रभो समाहितं ते हृदयं यत्रेमान् परिवत्सरान् सा त्वां ब्रह्मन् नृपवधूः काममाशु भजिष्यति यात आत्मभृतं वीर्यं नवधा प्रसविष्यति वीर्ये त्वदीये ऋषय आधास्यन्त्यञ्जसात्मनः त्वं च सम्यगनुष्ठाय निदेशं मौषत्तमः मयि तीर्थीकृताशेष क्रियार्थो मां प्रपत्स्यसे कृत्वा दयां च जीवेषु दत्त्वा चाभयमात्मवान् मय्यात्मानं स जगद्रक्ष्यस्यात्मनि चापि मां सहाहं स्वांशकलया त्वद्वीर्येण महामुने तव क्षेत्रे देवहूत्यां प्रणेष्ये तत्त्वसंहितां मैत्रेय उवाच एवं तमनुभाष्याथ भगवान् प्रत्यगक्षजः जगामबिन्दुसरसः सरस्वत्या परिश्रितात् निरीक्षतस्तस्य ययावशेष सिद्धेश्वराभिष्टुतसिद्धमार्गः आकर्णयन् पत्ररतेन्द्रपक्षैः उच्चारितं स्तोममुदीर्णसाम अतः सम्प्रस्थिते शुक्ले कर्दमो भगवान् ऋषिः आस्ते स्म बिन्दुसरसि तं कालं प्रतिपालयन् मनुस्यन्दनमास्थाय शातकौम्बपरिच्छदम् आरोप्य स्वां दुहितरं सभार्यः पर्यटन्महीं तस्मिन् सुधन्वन्नहनि भगवान् यत्समादिशत् उपायादाश्रमपदं मुनेशान्तव्रतस्य तत् यस्मिन् भगवतो नेत्राण्यपतन्नश्रुबिन्दवः कृपया सम्परीतस्य प्रपन्नेऽर्पितया भृशं तद्वै बिन्दुसरो नाम सरस्वत्या परिप्लुतं
पुण्यं शिवामृतजलं महर्षिगणसेवितं पुण्यद्रुमलताजालैः कूजत्पुण्यमृगद्विजैः सर्वतोफलपुष्पाढ्यं वनराजिश्रियान्वितं मत्तद्विजगणैर्गुष्टं मत्तभ्रमरविभ्रमं मत्तबर्हिनटाटोपम् आह्वयन्मत्तकोकिलं कदम्बचम्बकाशोककरञ्जबकुलासनैः कुन्दमन्दारकुडजैः सूतपोतैरलङ्कृतं कारण्डवैप्लवैर्हंसैः कुररैश्चलकुक्कुटैः सारसैश्चक्रवाकैश्च चकोरैर्वल्गुपूजितं तथैव हरिणैक्रोडैः श्वाविद्गवयकुञ्जरैः गोबुच्छैर्हरिभिर्मर्कैः नकुलैर्नाभिभिर्वृतं प्रविश्य तत्तीर्थवरम् आदिराजः सहात्मजः ददर्श मुनिमासीनं तस्मिन् हुतहुताशनं विद्योतमानं वपुषा तपस्युग्रयुजाचिरं नातिक्षामं भगवतः स्निग्धापाङ्गावलोकनात् तद्व्याहृतामृतकला पीयूषश्रवणेन च प्रांशुं पद्मफलासाक्षं जटिलं चीरवाससम् उपसंश्रित्य मलिनं यथार्हणमसंस्कृतम् अथोडजमुपायातं हृदेवं प्रणतं पुरः सपर्यया पर्यगृह्णात् प्रतिनन्द्यानुरूपया गृहीतार्हणमासीनं संयतं प्रीणयन्मुनिः स्मरन् भगवतादेशम् इत्याहश्लक्ष्णया गिरा नूनं चङ्ग्रमणं देव सदां संरक्षणाय ते वदाय चासतां यस्त्वं हरे शक्तिर्हि पालिनी यो अर्घ्येन्तु अग्नीन्द्रवायूनां यमधर्मप्रचेतसां रूपाणि स्थान आदत्से तस्मै शुक्लाय ते नमः नयदारतमास्ताय जैत्रं मणिगणार्पितं विस्फूर्जच्छण्डकोदण्डो रतेन त्रासयन्नगान् स्वसैन्यसरणक्षुन्नं वेपयन्मण्डलं भुवः विकर्षन् बृहतीं सेनां पर्यटस्यंशुमानिव तदैव सेदवः सर्वे वर्णाश्रमनिबन्धनाः भगवद्रचिता राजन् भित्येरन्बत दस्युभिः अधर्मश्च समेधेत लोलुपैर्व्यङ्गुशैर्नृभिः शयाने त्वयि लोकोऽयं दस्युग्रस्तो विनश्यति अताभिपृच्छे त्वां वीर यदर्थं त्वमिहागतः तद्वयं निर्व्यलीकेन प्रतिपद्यामहे हृदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे एकविंशोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। ओम श्रीकृष्णार्पणमस्तु। हरिः ओम। श्रीगुरुभ्यो नमः। हरिः ओम।